वीरः हनुमान्। सुग्रीवस्य मन्त्री हनुमान्। इन्द्रस्य साहाय्यं प्राप्य सन्तुष्टः राहुः आत्मनि पुनरपि धैर्यं पूरयित्वा आञ्जनेयस्य समीपं गतवान्। आञ्जनेयः राहुम् एकवारं तीक्ष्णया दृष्ट्या दृष्टवान्। अनन्तरं तम् अपि फलं मन्यमानः ग्रहीतुम् अग्रे गतवान्। उग्ररूपेण आगच्छन्तम् आञ्जनेयं दृष्ट्वा नितरां भीतः राहुः ततः पलाय्य इन्द्रस्य समीपं गतवान्। सः दुष्टः मां मारयितुम् आगच्छन् अस्ति, कृपया रक्षतु। अहं महता वेगेन ततः पलायितवान्, अतः अत्र आगन्तुं शक्तवान्। यदि अहं वेगेन धावनं न कुर्याम् तर्हि सः माम् अमारयिष्यत् एव। इदानीं भवान् एव शरणं मम देवदेव, भवता कृपया रक्षणीयः अहम् इति दैन्येन इन्द्रं प्रार्थितवान् च। भीतिः मास्तु, तं दुष्टं बालम् अहं दण्डयिष्यामि इति वदन् इन्द्रः ऐरावतम् अग्रे प्रेरितवान्। गाम्भीर्येण आगच्छन्तं गजं दृष्ट्वा आञ्जनेयः चिन्तितवान्, एतत् फलं श्वेतम् अस्ति, स्थूलम् अपि अस्ति। एतस्य खादनेन मम बुभुक्षा शान्ता भवेत् इति। अतः सः ऐरावतस्य दिशि अग्रे गतवान्। आञ्जनेयं दृष्ट्वा ऐरावतः भीतः अभवत्, ततः पलायनम् अकरोत् च। एतद् दृष्ट्वा कुपितः इन्द्रः आञ्जनेयम् उद्दिश्य वज्रायुधं क्षिप्तवान्। वज्रायुधप्रहारेण नितरां पीडितः आञ्जनेयः मूर्छितः सन् उदयार्द्रेः उपरि पतितवान्। वायुदेवः पुत्रस्य एतां दुर्गतिं दृष्ट्वा नितरां खिन्नः कोपवशं गतः सः सञ्चारं परित्यज्य मौनं स्थितवान्। वायुदेवस्य एतस्य निर्णयस्य कारणतः समग्रः लोकः पीडितः अभवत्। इदानीं किं करणीयम् इति लोके कोऽपि न जानाति स्म। अत्रान्तरे अञ्जनादेवी कुटीरं प्रत्यागतवती। अन्तः शय्यायां पुत्रः न आसीत्, अतः सा भीता सती उच्चैः रोदनं कर्तुम् आरब्धवती। तां सान्त्वयन् केसरी उक्तवान्, रोदनं मा करोतु, भवत्याः पुत्रः उदयन्त्यं सूर्यं फलं मन्यमानः तं ग्रहीतुं प्रयत्नं कृतवान्। राहुद्वारा एतं विषयं ज्ञात्वा कुपितः इन्द्रः एतम् उद्दिश्य वज्रायुधं क्षिप्तवान्। एतेन बालस्य हनुः भग्नः, सः उदयाचले अपतत्। इन्द्राय कुपितः वायुः सञ्चारं परित्यज्य मौनम् उपविष्टः अस्ति। एतया घटनया भवत्याः पुत्रस्य हितम् एव स्यस्यति, अतः चिन्तां रोदनं वा मा करोतु इति। एतानि वचनानि श्रुत्वा अञ्जना किञ्चिदिव समाहिता अभवत्। सा रोदनं स्थगितवती। रुष्टः वायुदेवः सञ्चारं परित्यक्तवान् इत्यतः सर्वे देवाः चिन्ताक्रान्ताः जाताः। ते ब्रह्मणः समीपं गत्वा उक्तवन्तः, इन्द्रः कोपेन वज्रायुधप्रहारेण आञ्जनेयं मूर्छितं कृतवान्। एतेन कुपितः वायुः सञ्चारं परित्यक्तवान्। वायोः सञ्चारस्य अभावात् लोकः सङ्कटग्रस्तः जातः अस्ति। इदानीं भवान् एव शरणम् इति। ब्रह्मा हंसम् आरुह्य वायोः समीपं गत्वा तम् उक्तवान्, वत्स, सर्वव्यापी भवान् सर्वेषां प्राणिनां प्राणभूतः अस्ति। एतादृशः भवान् रुष्टः सन् सञ्चारं परित्यजति चेत् लोकस्य का वा गतिः? किम् एतद् उचितम् इति। वायुः प्रत्युत्तरं किमपि न दत्तवान्। मूर्छितम् आञ्जनेयं ब्रह्मणः पादयोः पुरतः स्थापयित्वा नमस्कृत्य मौनं स्थितवान्। ब्रह्मा तं बालं हस्तेन स्पृष्टवान्। सः बालकः सचेतनः जातः। एतेन वायोः दुःखम् अपगतम्। सः सन्तोषेण लोकसञ्चारार्थं निर्गतः। ब्रह्मा देवताः उद्दिश्य उक्तवान्, एषः बालकः
त्रीन् लोकान् अपि तोषयिष्यति। एषः शिवस्य अंशेन जातः, अतः वरदानेन एतम् अनुगृह्णीमः वयम् इति। एषः वेदज्ञानं पूर्णतः प्राप्नोतु इति भूमाता आञ्जनेयम् अनुगृहीतवती। जलतः अपायः यथा न आगच्छेत् तथा वरं दत्तवान् वरुणः। मृत्युतः वार्धक्यतः न मुक्तिः अनुगृहीता यमराजेन। युद्धे सदा जयः एव यथा स्यात् तथा वरः दत्तः कुबेरेण। विश्वकर्मा कनककुण्डलं दत्तवान्। इन्द्रः आञ्जनेयं हनुमान् इति नाम्ना आह्वयन् वज्रायुधतः अपायः यथा न स्यात् तथा वरं दत्तवान्। ब्रह्मा आञ्जनेयं चिरञ्जीवित्वेन अनुगृहीतवान्। अन्ये अपि देवाः विविधैः वरैः आञ्जनेयम् अनुगृहीतवन्तः। देवैः विविधैः अपूर्वैः वरैः अनुगृहीतः आञ्जनेयः महाभाग्यशाली अभवत्। अनन्तरं ब्रह्मा वायुदेवेन उक्तवान्, भवतः एषः पुत्रः अपूर्वं कीर्तिं प्राप्स्यति, कदापि अपजयं न प्राप्स्यति। धैर्येण एषः पर्वतः इव अचलः स्थास्यति। अणिमादिसिद्धीः प्राप्य सिद्धपुरुषः भविष्यति। एतस्मिन् धैर्यं, शौर्यं, दयागुणः च विशेषतः भविष्यति। एषः भाविजीवने बहूनि अपूर्वाणि कार्याणि करिष्यति इति। फलभ्रान्त्या सूर्यम् एव खादितुम् उद्युक्तस्य आञ्जनेयस्य सामर्थ्यातिशयं बहुधा प्रशंसन्तः देवाः ततः निर्गतवन्तः। वायुदेवः आञ्जनेयम् उन्नीय नीत्वा अञ्जनायै अर्पितवान्। पुत्रप्राप्त्या अञ्जना अतीव सन्तुष्टा। तस्याः नेत्राभ्याम् आनन्दाश्रूणि आगतानि। समीपे निवसन्तः मुनयः आश्चर्यपूर्वकं परस्परं वार्तालापं कुर्वन्ति स्म। सूर्यस्य समीपं गमनम् एव असाध्यं, यतः तादृशः उग्रः तापः तस्य। एवं स्थिते कश्चन बालः फलभ्रान्त्या सूर्यं ग्रहीतुं शक्तवान् इति तु आश्चर्याय एव इति। देवाः विविधैः अपूर्वैः वरैः पुत्रम् अनुगृहीतवन्तः इति श्रुत्वा केसरी अपि सन्तुष्टः। हनुमान् दिने दिने वर्धते, सः ज्ञानी सन् अपि औद्धत्येन व्यवहरति स्म। मातापितरौ तं सदा बोधयतः स्म यत् दुर्बलानां सज्जनानां च पीडनं सर्वथा अनुचितम् इति। किन्तु हनुमान् तु तयोः वचनं तृणीकृत्य व्यवहरति। स्वेच्छया सर्वत्र अटन् दिनानि यापयति। मुनयः चिन्तयन्ति स्म यत् लोककल्याणार्थं जन्म प्राप्तवान् एषः कथम् एव औद्धत्येन व्यवहरति इति। किन्तु ते तस्य औद्धत्यपूर्णं व्यवहारं सोढुम् अपि न शक्नुवन्ति। ब्रह्मणः अनुग्रहस्य कारणतः तं शापदानात् निग्रहीतुम् अपि न शक्नुवन्ति स्म ते। महत्या शक्त्या युक्तस्य एतस्य निग्रहणं न कृतं चेत् अनौचित्यं स्यात् इति चिन्तयन्तः ते हनुमान् स्वशक्तिं स्वयं यथा न जानीयात् तथा कृतवन्तः। एतस्य परिणामतः हनुमान् अकस्मात् परमसात्विकः जातः। पुत्रे जातम् एतत् महत्परिवर्तनं दृष्ट्वा अञ्जना केसरी च नितरां सन्तुष्टौ। कदाचित् अञ्जना हनुमन्तम् उक्तवती, वत्स, किष्किन्धायां वालिसुग्रीवनामकौ सहोदरौ निवसतः। मम माता अहल्या एव तयोः माता, अतः तौ भवतः मातुलौ। भवान् किष्किन्धां गत्वा सुग्रीवेण सह निवसतु। यदि केनापि कारणेन वालिसुग्रीवयोः मध्ये विवादः भवेत् तर्हि भवता कदापि वालिनः मारणार्थं प्रयत्नः न करणीयः इति। मातरं भक्त्या नमस्कृत्य तस्याः आशीर्वादं प्राप्य ततः निर्गत्य हनुमान् किष्किन्धां प्राप्तवान्। वाली सुग्रीवः च तं महत्या प्रीत्या स्वागतीकृतवन्तौ।
हनुमान् सुग्रीवस्य मन्त्री जातः। कदाचित् हनुमतः इच्छा जाता यत् वेदाः शास्त्राणि च अध्येतव्यानि इति। अतः सः स्नानादिकं समाप्य सूर्योदयसमये आकाशमार्गेण गतवान्। सूर्यस्य पुरतः स्थित्वा तं विनयेन नमस्कृतवान्। एतेन प्रसन्नः सूर्यः पृष्टवान्, भवतः इच्छा सफला भवतु। वत्स, केन उद्देशेन भवान् अत्र आगतः इति। वेदाः शास्त्राणि च अध्येतव्यानि इति इच्छया अहम् अत्र आगतः इति उक्तवान् हनुमान्। एवं वा, वेदशास्त्रादीनां पाठने मम महती इच्छा अस्ति एव, किन्तु अहं पर्वतानां मध्ये निरन्तरं सञ्चारं कुर्वन् भवामि। एवं स्थिते भवान् कथं वा मत्तः अध्ययनं कुर्यात् इति पृष्टवान् सूर्यः। तदा हनुमान् पृष्टवान्, महात्मन्, उदयाचलास्ताचयोः उपरि पादं स्थापयित्वा भक्तः विद्यां ग्रहीष्यामि उत भवन्तं निरन्तरम् अनुसरिष्यामि इति। हनूमतः एतत् उत्तरं श्रुत्वा सूर्यः नितरां सन्तुष्टः। सः हनूमन्तम् उक्तवान्, वत्स, भवादृशः जनः मया अन्यः न दृष्टः। भवान् उदयाचले अस्ताचले च एकैकं पादं स्थापयित्वा उत्तिष्ठतु। भवतः एतत् अपूर्वं सामर्थ्यं दृष्ट्वा सर्वे देवादयः सन्तुष्टाः भवन्तु नाम इति। यथा ज्ञापयति भवान् इति उक्त्वा हनुमान् सूर्यं प्रदक्षिणीकृत्य स्वशरीरं वर्धितवान्। चतुस्रुषु दिक्षु समग्रं प्रदेशम् अभिव्याप्य स्थितवान्। औन्नत्येन नक्षत्रलोकं प्राप्तवान्। हनुमतः एतत् रूपं दृष्ट्वा ब्रह्मदेवः आश्चर्यचकितः। सर्वे मुनयः देवाः च हनुमन्तं गौरवेण नमस्कृतवन्तः। सूर्यदेवस्य आश्चर्यं तु वर्णनातीतम्। सूर्यः हनुमन्तम् उक्तवान्, भवान् रुद्रस्यम् अवतारभूतः अस्ति। मम कीर्तिं वर्धयितुम् एव भवान् मम समीपम् आगतवान्। अहं भवन्तं किं वा पाठयेयम् इति। हनुमान् विनयेन उक्तवान्, महात्मन्, किं वदति भवान्? भवान् वेदस्य मूलपुरुषः। अतः भवन्तं विनयेन प्रार्थयामि यत् मां शिष्यत्वेन स्वीकृत्य त्रीन् वेदान् शास्त्राणि च अध्यापयतु इति। अनन्तरं सः पूर्वतरं सामान्यं रूपं धृत्वा सूर्यस्य रथस्य पुरतः विनयेन स्थितवान्। सूर्यः प्रतिघण्टं 70,000 योजनानि यावत् सञ्चरति। तेनैव वेगेन सञ्चरन् हनुमान् सूर्यस्य अभिमुखं स्थित्वा वेदान्, स्मृतीः, सर्वाणि शास्त्राणि च अधीतवान्। एवम् अध्ययनं समाप्य हनुमान् सूर्यं श्रद्धया नमस्कृत्य किष्किन्धां प्रत्यागतवान्। सुग्रीवम् अध्ययनविषयं विस्तरेण निवेदितवान् च। एतत् सर्वं श्रुतवतः सुग्रीवस्य हनूमद्विषयिणी प्रीतिः प्रवृद्धा। वाली सुग्रीवः च महत्या आत्मीयतया व्यवहरतः। तयोः पारस्परिकं प्रेम आदर्शप्रायम् आसीत्। वाली सुग्रीवयोः पिता वृक्षराजाः परलोकं गतः इत्यतः वाली कपिराजस्य राजा जातः। सुग्रीवश्च युवराजः जातः। वालिनः बलं पराक्रमं च अद्वितीयम् आसीत्। तेन सह युद्धं कृत्वा कोऽपि जयं प्राप्तुं न अर्हति स्म। सर्वान् राज्ञः जित्वा विजयगर्वेण उन्मत्तः रावणः कदाचित् किष्किन्धाम् आगत्य वालिनं युद्धार्थम् आहूतवान्। युद्धार्थम् आगतः वाली रावणं सम्यक् प्रहृतवान्। पराजितः रावणः वालिनः मित्रतां प्राप्य ततः निर्गतवान्। एतदनन्तरं कदाचित् दुन्दुभिः नाम राक्षसः वालिनं युद्धार्थम् आहूतवान्। गर्वितः दुन्दुभिः हिमवन्तं निन्दन् युद्धार्थम् आहूतवान् आसीत्।
तदा हिमवान् तम् उक्तवान् आसीत्, भवता सह युद्धं कर्तुं मम सामर्थ्यं नास्ति। भवत्सदृशः वाली इति कश्चित् किष्किन्धायाम् अस्ति। यदि इच्छति तर्हि तं युद्धार्थम् आह्वातुम् अर्हति इति। हिमवतः वचनेन प्रेरितः दुन्दुभिः मधुवनम् आगत्य वनं नाशयितुम् उद्युक्तः। वालिनम् अवाच्यैः शब्दैः निन्दितवान् सः। दुन्दुभेः आह्वानानुसारं वाली युद्धार्थम् आगतवान्। युद्धे तं मारयित्वा तस्य शरीरं विच्छिद्य सर्वासु दिक्षु क्षिप्तवान्। एवं क्षिप्तः शरीरभागः ऋष्यमूकपर्वते पतितः। केचन रक्तबिन्दवः तत्र तपः आचरतः मुनेः मातङ्गस्य उपरि पतिताः। एतेन क्रुद्धः मातङ्गः शापं दत्तवान् यत् वाली ऋष्यमूकपर्वतस्य उपरि पादं स्थापयति चेत् क्षणाभ्यन्तरे तस्य मरणं भविष्यति इति। अनन्तरकाले दुन्दुभेः पुत्रः मायावी वालिनः शत्रुः जातः। वालिना दुन्दुभिः मारितः आसीत् इति तु एकं कारणम्। अपरं कारणं कश्चन स्त्रीसम्बन्धी व्यवहारः। कदाचित् मायावी मध्यरात्रसमये किष्किन्धाम् आगत्य वालिनं कठोरैः शब्दैः निन्दन् युद्धार्थम् आहूतवान्। तदा वाली निद्रातः जागरितः सन् युद्धार्थं प्रस्थितवान् एव। सः शत्रोः गर्वप्रदर्शनं न सहते स्म। सुग्रीवः तारा च एतस्मिन् समये युद्धार्थं गमनं मास्तु इति उक्तवन्तौ, किन्तु वाली कस्यापि वचनं न श्रुतवान्। सुग्रीवः वालिनं युद्धनिर्गमनात् निवारयितुं न शक्तवान्। अतः सः स्वयं वालिनम् अनुसृतवान्। एतौ उभौ बलशालिनौ सहोदरौ दृष्ट्वा मायावी भीत्या ततः पलायितवान्। वाली सुग्रीवश्च उत्साहेन तम् अनुसृतवन्तौ। मायावी तौ सुदूरं नीतवान्। अन्ते पर्वतस्थां काञ्चित् गुहां प्रविष्टवान्। तस्याः गुहायाः द्वारा तृणगुल्मादिभिः आवृतम् आसीत्। यावत् अहं मायाविनं मारयित्वा न प्रत्यागमिष्यामि तावत् भवान् अत्रैव मां प्रतीक्षमाणः तिष्ठतु इति सुग्रीवम् उक्त्वा वाली गुहां प्रविष्टवान्। बहोः कालात् अनन्तरम् अपि वाली न प्रत्यागतः। तदा सुग्रीवः चिन्तितवान् यत् वाली अपायात् ग्रस्तः जातः स्यात् इति। अत्रान्तरे गुहातः रक्तधारा प्रवाहरूपेण निर्गता। उच्चैः आक्रन्दनम् अपि गृहातः आगतम्। एतत् सर्वं दृष्ट्वा सुग्रीवः निश्चितवान् यत् अग्रजः वाली मृतः एव इति। सः महत् दुःखम् अनुभवन् गुहद्वारं विशालशिलया पिधाय अग्रजम् उद्दिश्य निवापञ्जलिं समर्प्य शोकाकुलः सन् किष्किन्धां प्रत्यागतवान्। वालिनः गतिं श्रुत्वा सर्वे वानराः दुःखिताः अभवन्। ते ऐकमत्येन सुग्रीवं सिंहासने उपवेशितवन्तः। अनुवर्तते।